Namasarvebhyah. We will start today's session with Prarthana Shlokas. Vakratunda Mahakaya Suryakoti Samaprabha Nirvighnan Kuru Me Deva Sarvakaryeshu Sarvada Saraswati Namastubhyam Varade Kamarupini Vidyarambham karishyami siddhirbhavatu me sada. Gurur Brahma Gurur Vishnu Gurur Devo Maheshwaraha Guru Sakshat Parabrahma Tasmai Shri Gurave Namaha. सौन्दर्यलहरी कर्त्रे सर्वमङ्गलदायिने शङ्कराचार्यवर्याय यतिराजाय ते नमः. फिफ्टी-9th श्लोक. शांति एस भगिनी. नमस्कारं भगिनी. भगिनी स्फुरद्गण्डा भोगप्रति पुरस्कण्डा भोगः पुरस्कण्डा भोगस् भोग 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 हाँ. पुरस्कण्डा भोग भोग प्रतिफलितताटङ्कयुगलम् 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 ताटङ्क भगिनी ताटङ्क हाँ. प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये चतुश्चक्रं मन्ये चतुश्चक्रं मन्ये तव मुखमिदं तव मुखमिदं मन्मथरथं मन्मथरथं तव मुखमिदं मन्मथरथं तव मुखमिदं मन्मथरथम् यमारुह्य दृह्य यमारुह्य दृह्य त्यवनिरथमर्केन्दुचरणम् यवनिरतमर्केन्दुचरणम् महावीरो मारः प्रमथः पतये सज्जितवते प्रमथपतये सज्जितवते. Nice, धन्यवादः. Thank you. राधा कृष्ण स्वामी भगिनी. यस भगिनी. नमस्ते भगिनी. नमस्ते भगिनी. स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम्
चतुश्चक्रं मन्ये चतुश्चक्रं मन्ये चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् तव मुखमिदं मन्मथरथम् तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्य यमारुह्य द्रुह्य यमारुह्य द्रुह्य त्यवनिरथमर्केन्दुचरणम् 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 महावीरो मारः महावीरो मारः महावीरो मारः प्रमथपतये सज्जितवते प्रमथपतये सज्जितवते प्रमथपतये सज्जितवते नैस् भगिनि रम्या मुरुगेश भगिनी हाँ भगिनी नमस्ते भगिनी नमस्ते भगिनि स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम् स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्य त्यवनिरथमर्केन्दुचरणम् यमारुह्य द्रुह्य तव निरथम् मर्केन्दुचरणम् करेक्ट भगिनी One more time, Bagni. यमारुह्य द्रुह्य तव निरथमर्केन्दुचरणम् Yava niratha. यव निरथ Tyava niratha. अस्तु यमारुह्य द्रुह्य त्वय Tyava. त्यव निरथ मर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते महावीरो मारः प्रमथपतये सज्जितवते महावीरो मारः प्रमथपतये सज्जितवते Nice, Bagni. धन्यवाद धन्यवादः. विनोदा शेट्टी भगिनी नमस्ते भगिनी नमस्ते भगिनि. स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम् स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणम् यमारुह्य द्रुह्य निरत मर्केन्दुचरणम् यमारुह्य द्रुह्य यमनिरत मर्केन्दुचरणम् त्यवनिरथ भगिनि.
यवनिरत सारी त्यव यव यमारुह्य द्रुह्य यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते महावीरो मारः प्रमथपतये सज्जितवते महावीरो मारः प्रमथपतये सज्जितवते Nice. राधाराणी बसवतिनी भगिनी नमस्ते महोदय। नमस्ते भगिनी फुल श्लोक स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरथ मर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते। Nice भगिनी repeat third line भगिनी यमारुह्यद्रुह्यत्यवनिरथ मर्केन्दुचरणम्। Nice भगिनी उमाबाला श्रीधर भगिनी नमस्ते भगिनी अस्तु स्फुरद्गण्डा भोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते। धन्यवादः भगिनी। धन्यवादः we will move to next हेमा श्लोक शुभा शंकर भगिनी हाँ भगिनी सरस्वत्या सूक्तिः सरस्वत्या सूक्तिः सरस्वत्या सूक्तिः भगिनी सूक्तिः there is दीर्घं भगिनी सरस्वत्या सूक्तिः सरस्वत्या सूक्तिः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी अमृतलहरी कौशलहरी अमृतलहरी कौशलहरी पिबन्त्या शर्वाणि पिबन्त्या सर्वाणि पिबन्त्या सर्वाणि भगिनी शर्वाणि शङ्कराश पिबन्त्या शर्वाणि पिबन्त्या सर्वाणि पिबन्त्या सर्वाणि श्रवणचुलुकाभ्याम विरलम् श्रवणचुलुकाभ्यामविरलम् श्रवणचुलुकाभ्यामविरलम् विरलं भगिनी विरलम् विरलं and श्रवण शङ्कराश that is शङ्कराश श्रवणचुकुलाभ्यामविरलम् चमत्कारश्लाघा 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 चलितशिरसः कुण्डलगणः चलितशिरसः कुण्डलगणः चलितशिरसः कुण्डलगणः
झणत्कारैस्तारैः जनत्कारैस्तारैः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते प्रतिवचनमाचष्ट इव ते प्रतिवचनमाचष्ट इव ते धन्यवाद भगिनी धन्यवादः विद्या बालाजी भगिनी नमस्ते गुरुजी। सरस्वत्याः सूक्तिः सरस्वत्या सूक्तिः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी अमृतलहरी कौशलहरी अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि विबन्त्या शर्वाणि विबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् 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 चमत्कारश्लाघा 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 चलितशिरसः कुण्डलगणः चलितशिरसः कुण्डलगणः चलितशिरसः कुण्डलगणः झणत्कारैस्तारैः जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते प्रतिवचनमाचष्ट इव ते प्रतिवचनमाचष्ट इव ते Nice. ಧನ್ಯವಾದಗಳು ಗುರುಜಿ. ಗುರುಜಿ ಫಸ್ಟ್ ಲೈನ್ ಸಾಯಿ ವಿಸರ್ಗ ಕುಲಕರ್ಣಿ ಇದೆ ಭಗಿನಿ. ಅದೇ साई कुलकर्णी भगिनी सरस्वत्या सूक्तिः सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरीः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघा चरितशिरसः कुण्डलगणः चमत्कारश्लाघा चलितशिरसः कुण्डलगणः चमत्कारश्लाघा चलितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते Yes. शालिनी पै भगिनी भगिनी
सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरीः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् पिबन्त्या सर्वाणि श्रवणचुलिकाभ्यामविरलम् पिबत्या सर्वाणि श्रवणचुलिकाभ्यामविरलम् श्रवणचुलुकाभ्याम् भगिनि श्रवणचुलिकाभ्यामविरलम् I heard likara. There is लि lukabhyam. ओके चुलुकाभ्याम् ओके श्रवणचुलुकाभ्यामविरलम् Yes. चमत्कारश्लाघाचरितशिरसः कुण्डलगणः चमत्कारश्लाघाचलितशिरसः कुण्डलगणः चमत्कारश्लाघाचलितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते Nice. धन्यवाद धन्यवादः भार्गवी के भगिनी आं भगिनि फुल् श्लोक भगिनि सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणः झनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते Nice. हेमा रमेश भगिनी सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते Repeat first line भगिनि सरस्वत्या सूक्तिः अमृतलहरी कौशलगरीः सरस्वत्या सूक्तिः There is दीर्घं भगिनि सरस्वत्या सूक्तिः Nice. धन्यवादः माता शारदा शिवरामन भगिनी नमस्ते मम नमस्ते भगिनि सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते Nice. प्रभा संपत् भगिनी सरस्वत्या सूक्तिः अमृतलहरी कौशलहरिः विभन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम्
चमत्कारश्लाघा चालितशिरसः कुण्डलगणः चनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते. Repeat first 2 lines, Bhagini. सरस्वत्याशुक्तिः अमृतलहरी कौशलहरिः Laharihi. Huh? Laharihi. लहरीः बिभन्त्याः सर्वाणि श्रवणचुलुकाभ्यामविरलम्. In second line, Sharvani, Bhagini. There is no Okay. visarga. Sharvani. बिभन्त्याः सर्वाणि श्रवणचुलुकाभ्यामविरलम्. Nice, Bhagini. Thank you. ಧನ್ಯವಾದಗಳು. We will move to next shloka. P. Sumati Bhagini. Yes, Bhagini. असौ नासावंशः असौ नासावंशः असौ नासावंशः तुहिन गिरिवंशध्वजपटी तुहिनगिरवंशध्वजपटी तुहिनगिरवंशध्वजपटी गिरिवंश भगिनी तुहिनगिरिवंशध्वजपटी ध महाप्राण ध्वजपटी ध्वजपटी त्वदीयो नेदीयः त्वदीयो नेदीयः त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् फलतु फलमस्माकमुचितम् फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः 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 शिशिरकरनिश्वासगलितम् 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 समृद्ध्यायत्तासाम् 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 बहिरपि च मुक्तामणिधरः बहिरपि च मुक्तामणिधरः बहिरपि च मुक्तामणिधरः. Nice. धन्यवादः. Srilata Bhagini. नमस्ते भगिनी. असौ नासावंशः असौ नासावंशः असौ नासावंशः तुहिनगिरिवंशध्वजपटी दुहिनगिरिवंशध्वजपटी दुहिनगिरिवंशध्वजपटी तुहिन भगिनी ता तुहिनगिरिवंश तुहिनगिरिवंशध्वजपटी तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः त्वदीयो नेदीयः त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् फलतु फल अस्माकमुचितम् फलतु फल अस्माकमुचितम् फलतु फलमस्माकम् अस्तु भगिनि. फलतु फलमस्माकमुचितम् फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः
वहत्यन्तर्मुक्ताः वहत्यन्तर्मुक्ताः वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् शिशिरकरनिश्वासगलितं शिशिरकरनिश्वासगलितम् निश्वास भगिनी शिशिरकरनिश्वासगलितं शिशिरकरनिश्वासगलितं समृद्ध्यायत्तासाम् समृद्ध्यायद्दासां समृद्ध्यायद्दासां बहिरपि च मुक्ता मणिधरः बहिरपि च मुक्ता मणिधरः बहिरपि च मुक्ता मणिधरः Yes, nice. धन्यवादः भगिनी धन्यवादः वीणा शंकर भगिनी नमस्ते भगिनी नमस्ते भगिनी असौ नासावंशः तुहिनगिरिवंशध्वजपटी असौ नासावंशः स्तुहिनगिरिवंशध्वजपटी असौ नासावंशः स्तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् त्वदीयो ते नेदीयः फलतु फलमस्माकमुचितम् त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः Yes, nice. कामकोटि कृष्ण कुमार भगिनी नमस्ते भगिनी नमस्ते भगिनी असौ नासावंशः तुहिनगिरिवंशध्वजपटी असौ नासावंशक दुगिनगिरिवंशध्वजपटी असौ नासावंशक दुगिनगिरिवंशध्वजपटी नासावंशः शङ्करश भगिनी and गिरिवंश नासावंशक असौ नासावंशक दुगिनगिरिवंशध्वजपटी द्वितीयो पटी भगिनी there is no पटी पटी तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् त्वदीयो नेदीयः फलतु फलमस्माकमुचितम्
त्वदीयो नेदीयः. There is दीर्घं भगिनि. नेदीयः. त्वदीयो नेतियः नेतियः नेदीयः. द्वितीयो निर्दीयः Yes. फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम्. वगत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् वगत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः. समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः. धन्यवाद. सेङ्गणी पक्यं भगिनी. फुल श्लोका मैम. हाँ भगिनि. ओके. असौ नासा वंश दुगिनगिरिवंशत्वजपडी त्वदीयो नेतीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता हि शिशिरकरनिश्वासकलितम् समृद्ध्यात् यत्तासां बहिरपि च मुक्ता मणिधरः. Third line भगिनि. वहत्यन्तर्मुक्ताः. There is visargam. वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम्. Nice. Thank you. धन्यवादः. आर् विजयलक्ष्मी भगिनी. नमस्ते भगिनी. नमस्ते भगिनि. फुल श्लोक. असौ नाशावंशः तुहिनगरिवंशात्वजपटी त्वदीयो नेदीयः फलदु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यद्दासां बहिरपि च मुक्ता मणिधरः. Repeat first line भगिनि. असौ नासा वंशः तुहिनगिरिवंशत्वजपटी. Nice भगिनि. धन्यवादः. धन्यवादः. सेल्वी सुब्रमण्यन भगिनी. भगिनी. फुल श्लोक भगिनि. असौ नासा वंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः. Nice भगिनि. धन्यवादः. ललिताम्बाळ भगिनी.
फुल श्लोक भगिनी। असौ नासा वंशः तुहिनगिरिवंशत्वजपटि त्वदीयो नेतीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ताः शिशिरतरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणितरः। धन्यवादः। These 3 shlokas. स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य दृह्यत्यवनिरत मर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचरितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशः तुहिनगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरः। शांति मंत्रम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। धन्यवाद सर्वेभ्यः।